यवर्णे तपसोति याजो वनस्पतिस्तो वृक्षोत बिल्वः तस्य फलानि तपसानि बन्धु मान्त्रायाश्च भार्या लक्ष्मीः उपयतु मां देवसकः कीर्तिश्च मणिना सह प्रातभूतोऽस्मि नास्त्यस्मिन् कृतिवृद्धिं ददातु मे शुक्तिवाशामलां ज्येष्ठाम लक्ष्मीं नाशयाम्यः भवतीं वन्वृद्धिं च सर्वान् गन्धद्वाराङ्गराधर्षां नित्यपुष्टां करिष्वणे ईश्वरीं सर्वभूतानां दाम्योपहरिष्यम् मनसः काममा कोतिं वाचा सत्यमसीमहे पशूनां रूपमन्नस्य महिषी श्रैराम्यसः कर्दमेन प्रजा भूता मयि संभवकर्दम स्वयं वासे मे कुले मातरं पद्ममालये आपः सृजन्तु सिद्धानि चिकलि तव समे गृहे आदां मुस्करणीं पुष्टिं पिङ्गलां पद्ममालिनी चन्द्रां हृणमयीं लक्ष्मीं जातवेदो महावः आर्द्रां व्याकरणीं जष्टिं सुवर्णां हेममालिनी सूर्यां हृणमयीं लक्ष्मीं जातवेदो महावः काम आवह जातवेदो लक्ष्मी मनभगामिनी यस्यां हृणिर्भूतं गावो दास्यस्वान् विन्धेयं पुरुषाणां यस्ते प्रयतो भूत्वा जुहियादा जगन्मः सुप्तं पञ्चसर्चं च श्रीकामः सततं लभे श्रेष्ठते लक्ष्मी च प्रियाहोरात्रे पार्श्वे नक्षत्राणि रूपां श्रियो यातं मा